ॐ गणपतये नमः ॐ भद्रं कर्णेभि श्रृणुयाम् देवः भद्रं पश्ये माक्षभिर्यजत्रः स्थिरै रङ्गैः स्तुष्ट्वाँ सस्तनूभिः व्यशेम देवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति सार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् भर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षात् आत्मासि नित्यम् हृतम् वच्मि सत्यम् वच्मि अव त्वम् माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्धातात् अवाधरात्तात् सर्वतो माम् पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममया त्वम् सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् त्वो जायते सर्वम् जगदिदम् त्वति सर्वं जगदिदम् त्वयि लयमेष्यति सर्वम् जगदिदम् त्वयि प्रत्येति त्वम् भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक् पदानि त्वम् गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वाम् योगिनो ध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मभूर्भुवस्वरो गणादिम् पूर्वमुच्चार्य वर्णादिम् तदनन्तरम् अनुस्वारः कर्तरः अर्धेन्दुलसितम् पारेण रुद्धम् एतत्तव मनुस्वरूपम् पार पूर्व अपारो मध्यमूपम रूपम नाद संधानम संहिता संधि सैषा गणेश विद्या गणत ऋषि निश्रु गायत्री छंदा गणपतिर्देता गम गणपत नम एक दंताये वक्रतुंडा धीमह तन्नो दंति प्रचोदया एकदन्तम् चतुरहस्तम् पाशनम् कुशधारणम् रदम् च वरदम् हस्तै बिभ्राणम् वूषपध्वुजम् रक्तम् गण्डोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैसु पूजितम् भक्तानुकम्पिनम् देवम् जगत्तारणभृच्युतम् आविर्भूतम् च सृष्ट्यादौ प्रकृतये पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते हसुलंभोदराय एकदन्ताय विघ्ननाशिनी शिवसूताय श्री वरदमूर्तये नमः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापात् प्रमुच्यते सायमधियानो दिवसः कृतम् पापम् नाशयति प्रातरधीयानो रात्रिकृतम् पापम् नाशयति सायम् प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षम् च विन्दति इदमथर्वशीर्षम् अशिष्याय न देयम् यो यदि मोहाद् दास्यति सपापीयान् भवति सहस्रावर्तनात् यम् यम् काममधीते तम् तमनेन साधयेत् अनेन गणपतिम् अभिषिञ्चति स वाग्मे भवति चतुर्थ्या मनश्रम् जपति स विद्यावान् भवति इत्यथर्वणवाक्यम् ब्रह्माध्यावरणम् विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलम् वाप्नोति यः साजः समिद्धिर्यजति स सर्वम् लभते स सर्वम् लभते अष्टौ ब्राह्मणान् सम्यग् ग्राहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्याम् प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवम् वेद इत्युपनिषत् ओम् सहनावतु सहनं भुनक्तु सह वीर्यम् करवावहै तेजस्विना वधितमस्तु मा विद्विषावहै ओम् भद्रं कर्णेभिः श्रुणुयाम् देवः भद्रम् भद्रम पश्ये माक्षभिर्यजत्रः स्थिरैरङ्गैः स्तुष्ट्वाङ् व्यशेम देवहीतम् यदायुः ओम् स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न स्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः